हरिः ओम् श्रीगुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. ॐ नमो भगवते वासुदेवाय. ॐ नमो नारायणाय. श्रीमन्नारायणीयं दशकं 38 श्लोका 8 त्वत्प्रेरितः तदनु त्वत्प्रेरितः तदनु त्वत्प्रेरितस्तदनु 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 नन्दतनूजया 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 ते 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 त्वत्प्रेरितस्तदनु नन्दतनूजयाते त्वत्प्रेरितस्तदनु नन्दतनूजयाते त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासम् आरचयितुं व्यत्यासम् आरचयितुं व्यत्यासमारचयितुं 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 स हि शूरसूनुः स हि शूरसूनुः स हि शूरसूनुः व्यत्यासमारचयितुं स हि शूरसूनुः व्यत्यासमारचयितुं स हि शूरसूनुः व्यत्यासमारचयितुं स हि शूरसूनुः त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुं स हि शूरसूनुः त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुं स हि शूरसूनुः त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुं स हि शूरसूनुः त्वां हस्तयोः अधृत त्वां हस्तयोरधृत त्वां हस्तयोरधृत चित्तविधार्यम् आर्यैः चित्तविधार्यमार्यैः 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 त्वां हस्तयोरधृत चित्तविधार्यमार्यैः त्वां हस्तयोरधृत चित्तविधार्यमार्यैः त्वां हस्तयोरधृत चित्तविधार्यमार्यैः अम्भोरुहस्थ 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 कलहंसकिशोररम्यं कलहंसकिशोररम्यं कलहंसकिशोररम्यम् अम्भोरुहस्थकलहंसकिशोररम्यम् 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 त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्थकलहंसकिशोररम्यम् त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्थकलहंसकिशोररम्यम् त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्थकलहंसकिशोररम्यम् त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारिचयितुं स हि शूरसूनुः त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्थकलहंसकिशोररम्यम् त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुं स हि शूरसूनुः
त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्थकलहंसकिशोररम्यम् त्वत्प्रेरितस्तदनु नन्दतनूजया ते व्यत्यासमारचयितुं सहिशूरसूनुः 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 त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्थकलहंसकिशोररम्यम्